सर्गः सलम्भ शिखरे लम्बे लम्बतो सन्निभे सत्त्वमास्ताय मे धावी हनुमान्मारुतात्मजः निशिलङ्काम् महासत्त्वो कुञ्जरः रम्यकाननतो याढ्याम् पुरी ब्रावणपालिताम् शारदाम्बुदरप्रख्यैः भवने रूपशोभिता सागरोपम निर्घोषां सागरा नीलसेविता सुपुष्ट बलसंपुष्टा यथैव विटपावती चारु तोरण निर्युहा पाडुर द्वार भुजगा चरितां गुप्तां शुभा भोगवती मिवा तामस्विद्युत्खना कीरणां जोतर गणनिशेविता चंडमारुत निर्हादा यथा चाप्य मरावती शातकुंभे नमहता प्राकारेणाभि संवृता किंकिणी जाल घोषा भी पताका भिरलंकृता आसाद्य सहसा हृष्टा प्राकारम अभिपेदिवा विस्मया

तुरिया भरण क्रौचबर्ण संगुष्टिषेवितूरिया निर्घोषिता वस्पो कसार प्रतिमा समीक्ष नगरी तत खमीपापति ला जहर्ष हनुमा लंका राक्षसाधिपते शुभा अनुतमा मृधि

हरेश्चकुश कुश रक्षस्य कपि मुख्यस्य वामचायिवा गतेरभवे सामी महाबाहो बाहो राघवस्य पराक्रमम लक्ष्पणस्य च विक्रातम अभवत् प्रीतिमान कपि ही नाभ्रत नवसनो पेताम गोष्टागारामतं सिकात ष्टतिमिरा दीपैः आस्वरैश्च महाग्रहैः नगरी प्राक्षसेन्द्रस्य सददर्श महाकपिः अथ सा हरिशार्दूलम् प्रविशन्तम्पिम् नगरी स्वेदरूपेण ददर्श पवनात्मजम् सातम् हरिवरम् दृष्ट्वा लङ्कारावणपालिता स्वयमेवोत्थिता तत्र विकृताननदर्शना पुरस्तात्तस्य वीरस्य वायुसूनोरतिष्ठत उञ्चमाना महानादम् अब्रवीत्पवनात्मजम् कस्त्वम् केन च कार्येण इह प्राप्तो वनालय कथय तत्त्वम् यावत्प्राणा धरन्ति ते न शक्यम् खल्वियम् लङ्का प्रवेष्टुम् वा रक्षिता रावणबलैः अभिगुप्ता समन्ततः अथ वीरो हनुमानग्रतस्थिताम् कथयिष्यामि तत्तत्त्वम् यत् माम् त्वम् परिपृच्छसे का त्वम् विरूपनयना पुरद्वारेव तिष्ठसे किमर्थम् चापि माम् क्रोधान् निर्भर् सयसि दारुणे हनुमद्वचनम् श्रुत्वा लंका सा कामी उवाच वचनम क्रुद्धा परुषं पवनात्मज अहम राक्षसराजस्य रावणस्य रावण से महात्म आज्ञा प्रतीक्षा दुर्दर्शा रक्षा नगरी दशक्यमज्ञा प्रवेशु नगरी अदय प्राण पेनि मया अहम् हि नगरी लङ्का स्वयमेव प्लवङ्गम सर्वतः परिरक्षामि अतस्ते कथितम् मया लङ्काया वचनम् श्रुत्वा हनुमान् मारुतात्मजः यत्नवान् स हरिः श्रेष्ठः स्थितशैलकिवापरः सताम् स्त्रीरूपविकृताम् दृष्ट्वा वानरपुङ्गवः आभभाषे मेधावी

भूय एव पुनर्वाक्यम् बभाषे परुषाक्षरम् मामनिर्जित्य दुर्बुद्धे राक्षसेश्वर पालितां दशक्यम् भृद्यते द्रष्टुम् वा न ततः स हरिशार्दूलः दृष्ट्वा भद्रे पुनर्यास्ये यथागतम् कृत्वा महानादम् सा वै लङ्का भयङ्करम् दले नवानरश्रेष्टम् ताडयामास वेगिता तत स हरिशार्दूलो लङ्कया ताडितो वृषम् दनादसु महानादम् वीर्यवान् मारुतात्मजः ततः संवर्तयामास वामहस्तस्य सोऽलीः मुष्टिना भिजघानैना हनुमान् क्रोधमूर्छितः स्त्री चेति मन्यमानेन नातिक्रोधः स्वयम् कृतः सा तु तेन प्रहारेण विफलाङ्गीनिषाचरी पपादसहसा भूमौ विकृताननदर्शना ततस्तु हनुमान् वीरः ताम् दृष्ट्वा विनिपातिताम् कृपाम् चकार तेजस्वी मन्यमानस्त्रियञ्च ताम् ततो वैवृषमुद्विग्ना लङ्का गद्गदाक्षरम् उवाच गर्वितं वाक्यम् हनुमन्तं प्लवङ्गमम् प्रसीद सुमहाबाहो रायस्व हरिसत्तम समये सौम्यतिष्ठन्ति सत्त्ववन्तो महाबलाः अहं तु नगरी लङ्का स्वयमेव प्लवङ्गम निर्जिताहं त्वया वीर विक्रमेण महाबला इदं च तथ्यं शृणु मे कुर्वन्त्या वै हरीश्वर स्वयं स्वयम् उवादत्तम् वरदानम् यथा मम यदा त्वा मानरः कश्चित् विक्रमान् तदा त्वया हि विज्ञेयम् रक्षसाम् मयमागतम् स हि मे समयः सौम्य प्राप्तोऽद्य दर्शनात् स्वयं भूविहितः सत्यो न तस्यास्ति व्यतिक्रमः सीतानिमित्तम् राज्ञस्तु रावणस्य दुरात्मनः रक्षसां चैव सर्वेषां विनाशः समुपागतः तत्प्रविश्य हरिश्रेष्ठ पुरीं रावणपालिता स्व सर्वकार्याणि यानि यानीह यानी वाञ्छसी प्रविश्य शापोपहताम् हरीश्वर पुरीं शुभाम् राक्षसमुख्यपालिताम्